भूषणसारे तत्र उपपत्तिं प्रदर्शयति। यदि पक्षेऽपि पत्यर्थः कारकञ्च नञादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्याः स्पृहि कल्पना। महानसवत् पर्वतो वह्निमान् पर्वतो वह्निमान् धूमात् इति अनुमानवाक्यमस्ति। तत्र पक्षः भवति पर्वतः, अतः पर्वतो वह्निमान् धूमात् इति हेतुः। तत्र वाक्ये क्रियापदम् अपेक्षितमिति। पर्वतः वह्निमान् भवितुमर्हति धूमात् महानसवद् इति वेदान्तिनः वदन्ति। एवञ्च वेदान्तिकृतप्रयोगे प्रतिज्ञा अस्ति। प्रतिज्ञायां क्रियापदप्रयोगो वृथा इति क्वचित् तर्कग्रन्थे दूषितमस्ति। तत्र उच्यते, तत्र यदि पक्षेऽपि वत्यर्थः कारकं च नञादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्याः स्पृहि कल्पना। पक्षे पर्वतः वह्निमान् इत्यत्र वह्निमान् वह्निमान् इति तद्वत् अन्यत्रापि एवं तत्र धूमात् इति हेतुमुक्त्वा पर्वतो वह्निमान्। महानसवत् तत्र महानसवदिति उदाहरणं। महानसे यथा धूमे सति वह्निरस्ति तथा अत्र पर्वते धूमः दृश्यते, अतः पर्वतः वह्निमान्। महानसवद् इत्यत्र वदिप्रत्ययस्य वत् इत्यस्य मतु पर्वतो वह्निमान् धूमात् महानसवद् इत्यत्र वदिप्रत्ययः तत्र तस्यैव इति वदिप्रत्ययः अस्ति। तस्य अर्थः सादृश्यं। तत् सादृश्यं पक्षे पर्वते अन्वेति। तत्र वेदान्तिनः वदन्ति भवितुमर्हति इति। क्रियायाः आवश्यकता अस्ति इति ते चिन्तयन्ति। परन्तु तार्किकाः वदन्ति तिङन्तस्य आवश्यकता नास्ति। तत्र पत्यर्थः पक्षे अन्वेति, पर्वतः इत्यत्र अन्वेति। तद्वत् कारकं नञादिषु भूतलेन घटः इत्यत्र तिङन्तस्य अभावेपि व्यापारः नास्ति चेदपि तत्र नञादिषु नञर्थे अभावे कारकमन्वेति। भूतले इति अधिकरणे घटः इति प्रथमान्ते च न इति निपातस्य अर्थः अभावः अन्वेति। तत्र बोधः भवति, अतः क्रियायाः अध्याहारः न अपेक्ष्यते इति केचन नैयायिकाः। एवं तर्हि तत्र तान् प्रति वयं वदामः
किं त्यज्यतां तर्हि चतुर्थ्याः स्पृहि कल्पना। भूषणसारवाक्यं पठामः। पर्वतो वह्निमन् धूमात् महानसवत् भूतले न घटः भूतले घट इत्यादि पदात्। एवम् आदिषु अनुशासनविरोधेऽपि यदि साधुत्वम् अन्यबोधश्च अभ्युपेयते तर्हि चतुर्थ्याः स्पृहि कल्पनापि त्यज्यताम्। पर्वतो वह्निमान् इत्यत्र साधुत्वम् अनुशासनं विरुद्ध्य साधुत्वं वयं स्वीकुर्मः। अनुशासनानुसारेण तत्र क्रियापदम् आवश्यकं, व्यापारे एव अन्वयः। एवं तादृशव्यापारे अन्वयार्थम् अत्याहारादि अपेक्षते अस्ति, तत्सर्वं मास्तु इति अनुशासनविरोधे भवन्तः वदन्ति चेत् अत्र चतुर्थ्याः प्रयोगे स्पृहि कल्पनापि त्याज्य। चतुर्थ्याः पुष्पेभ्यः स्पृहयति इत्यत्र पुष्पेभ्यः इति चतुर्थी, स्पृहेरीप्सितः इति अनुशासनबलात्। एवं नैयायिकाः तत्र यत्र चतुर्थी अस्ति एवं दृश्यते तर्हि तत्र स्पृहधातुं कल्पयन्ति। एवञ्च स्पृहधातोः अध्याहारं ते अङ्गीकुर्वन्ति। अनुशासनमस्ति इति कारणेन। परन्तु यदि अत्र पक्षे वत्यर्थः अनुशासनविरोधे अन्वे तर्हि अत्रापि पुष्पेभ्यः इति प्रयोगं दृष्ट्वा तत्र स्पृहेः कल्पनापि त्यज्यतां नाम। तत्र साधुत्वार्थं स्पृहेति इत्यादि स्पृहधातोः प्रयोगं वाञ्छन्ति, तदपि त्यज्यतां नाम। किं कारणम्? अनुशासनस्य उभयत्रापि तौल्यमस्ति। अनुशासन अनुरोधतौल्ये अर्थजरतीयम् अयुक्तम्। अर्थजरतीयं नाम भागस्य स्वीकारः, भागस्य त्यागः। जरत्याः अर्थम् अर्थजरति, वृद्धायाः शरीरस्य अर्थम्। एवं तादृशरीत्या यदस्ति अर्थजरतीयम्, अर्थजरतीयन्यायः अस्ति। जरत्याः अर्थं कामयते, अर्थं न कामयते च। जरत्याः अर्थं कामयते, अर्धं न कामयते, मुखं न कामयते, परन्तु शरीरस्य अपरभागः काम्यते। एवञ्च तद् अयुक्तम्, अर्थजरतीयमयुक्तम्। यदि एकं स्वीक्रियते तर्हि अपरमपि स्वीकर्तव्यम्। यदि तत्र पक्षे वत्यर्थः तात्वर्थभावनां विना अन्वे तर्हि चतुर्थी श्रवणे स्पृहि कल्पना अपि त्यज्यताम्। अथ पुष्पेभ्यः इत्यादि स्थलेषु स्पृहधातोः अध्याहारः आवश्यकः इति स्वीक्रियते तर्हि
अनुमानवाक्येपि अत्याहारः करणीयः। कारणं किम्? अनुशासनम् उभयत्रापि तुल्यम्। अतः शास्त्रेण अनुशिष्टस्य आशयस्य क्वचिद् स्वीकारः क्वचिद् अस्वीकारः इति न युज्यते। पुनः केषाञ्चित् प्रत्ययानाम् अर्थस्य क्रियैव अन्वयः इति भूषणसारे उच्यते। एवं कर्त्रादौ विहितानाम् इन्यादीनां क्रियैव अन्वयः इत्याह। अविग्रह गतादिस्ता यथा ग्रामादिकर्मभिः क्रिया संबध्यते तद्वत् कृतपूर्व्यादिषु स्थिता। कारिका अविग्रह गतादिस्ता यथा ग्रामादिकर्मभिः क्रिया संबध्यते तद्वत् कृतपूर्व्यादिषु स्थिता। अविग्रह गतादिस्ता क्रिया ग्रामादिकर्मभिः संबध्यते। अविग्रह इत्यस्य अर्थः कः? विविच्यग्रहः विग्रहः। न विविच्यग्रहः यस्याः विविच्यग्रहणं न विद्यते यस्याः सा अविग्रह। अविग्रह नाम विशेषतया पृथक् ग्रहणं नास्ति यस्याः सा क्रिया गतादिस्ता क्रिया। कुत्र? ग्रामं गतः। ग्रामं गतः इत्यत्र गतः तत्र गमुधातुः कृतप्रत्ययः। कृतप्रत्ययस्य अर्थः कर्ता अस्ति। तत्र गतः इत्यत्र क्रिया गमनक्रिया गुणीभूता। एवञ्च सा अस्ति। पुनः सा क्रिया ग्राम इति कर्मणा अन्वेति। ग्रामं गतः इत्यत्र कृतप्रत्ययार्थगुणीभूतापि क्रिया ग्रामादिकर्मभिः संबध्यते। यथा एवं तथा कृतपूर्वी कटम् इत्यत्रापि गुणभूता इन्यादिभिः संबध्यते। कृतपूर्वी कटम् कटं कृतं पूर्वमनेन इत्यत्र इति विग्रहे इनि इति प्रत्ययः आगच्छति। पूर्वादिनिः सपूर्वाच्च। पूर्वादिनिः सपूर्वाच्च पूर्वं कृतम् अनेन इत्यर्थे कृतपूर्वी इति शब्दस्य प्रयोगः। एवञ्च पूर्वं कृतः अथवा पूर्वं कृतम् अनेन इत्यर्थे पूर्वशब्दादिनि प्रत्ययः भवितुमर्हति। पुनः कृतपूर्वशब्दादपि सपूर्वाच्च इति सूत्रेण इनि प्रत्ययः आगच्छति। पूर्वं कृतम् अनेन तत्र कृतपूर्वी कटमित्यत्रापि गुणभूता क्रिया कृतं पूर्वमित्यत्र कृत इत्यत्र
गुणभूता क्रिया अस्ति, सा क्रिया इन्यर्थेन कर्त्रा अन्वेति। ग्रामं गतः इत्यत्र क्रान्ते गुणभूता क्रिया ग्राम इति कर्मणा यथा अन्वेति तथा कृतपूर्वी कटः इत्यत्र कृतपूर्वी कटम् इत्यत्र यः कटं पूर्वं कृतवान् कृतपूर्वी कटम् इति प्रयोगे इन्यर्थे कर्तरि गुणभूता क्रिया कृत इत्यत्र धात्वर्थत्वेन विद्यमाना क्रिया अन्वेति। तदानीं न च वृत्तिमात्रे समुदायशक्तेर्वक्ष्यमाणत्वात् तत्र अन्तर्गता भावना पदार्थैकदेशीति कथं तत्र अन्वेह इति वाच्यं। तत्र पूर्वपक्षः स्यात्। वृत्तिमात्रे सर्वासु वृत्तिषु समुदायशक्तिः अस्ति, समुदाये एव शक्तिः, एवञ्च समुदायशक्तेः वक्ष्यमाणत्वात् तत्र अन्तर्गता भावना समुदाय अर्थे अंतर्गता भावना पदार्थैकदेशः पदार्थस्य एकदेशः इति कथं तत्र अन्वेह। पदार्थः पदार्थेन अन्वेति न तु तदेकदेशेन। एवं तर्हि कथम् अत्र कृतपूर्वी इत्यत्र कृतपूर्व इति समुदाये अंतर्गता भावना इनिप्रत्ययेन सम्बध्यते इति प्रश्नः। समासः वृत्तिः भवति। समासे खलु भिन्नैव शक्तिः पङ्कजशब्दो इत्यादि प्रमाणमस्ति। तद् सर्वत्रापि एवं स्वीक्रियते। समासवृत्तौ एव इति न अन्यत्रापि सर्वासु वृत्तिषु समुदायशक्तिः अस्ति। एवञ्च तत्र अवयवभूतानां समुदायः विशिष्टमर्थं बोधयति, न तु अवयवार्थं बोधयति इति अस्माकं न्यायस्य आशयः। तर्हि अत्र कथं वृत्त्यर्थस्य एकदेशे अन्यः भवति इति प्रश्नः। एवं न प्रष्टव्यम्, एवं न वाच्यं। न च वृत्तिमात्रे समुदायशक्तेर्वक्ष्यमाणत्वात् तत्र अन्तर्गता भावना पदार्थैकदेशे इति कथं तत्र अन्वेह इति वाच्यम्। एवं गतः इत्यत्र अन्तर्गता भावना गमनक्रिया कथं ग्रामेण अन्वेति। ग्रामादिकर्मभिः कथं गुणभूता क्रिया अन्वेति इति प्रश्नः। तत्र नित्यसापेक्षेषु एकदेशेऽपि चैत्रस्य नप्ता देवदत्तस्य गुरुकुलम् इत्यादौ
तथा अत्र अन्वयाभ्युपगमात् नित्यसापेक्षेषु अपि नित्यसापेक्षेषु एकदेशेपि देवदत्तस्य गुरुकुलं चैत्रस्य नप्ता इत्यादौ इव अन्वयाभ्युपगमात् देवदत्तस्य गुरुकुलं गुरुकुलं गुरोः कुलं गुरुकुलं एवञ्च समासे गुरुशब्दस्य अर्थः गुणीभूतः एवं देवदत्तस्य यत्र कुत्र अन्वेति तत्र समासवृत्त्या यः अर्थः विशिष्टः अर्थः लिप्यते गुरोः कुलं तत्र देवदत्तस्य इति कथम् अन्वेति देवदत्तस्य इति गुरौ अन्वेति किं कारणं नित्यसापेक्षेषु एकदेशेऽपि अन्वयः भवति अत्र नित्यसापेक्षयोः गुरोः कुलस्य च समासः कृतः गुरुकुलमिति तत्र एकदेशभूतः गुरुपदार्थः तस्मिन् देवदत्तस्य अन्वयः एवं चैत्रस्य नप्ता इत्यत्रापि नप्तृपदार्थः अस्ति पौत्रस्य पुत्रः नप्ता जन्यस्य जन्यः नप्तृपदार्थः एवं चैत्रस्य नप्ता इति कथं प्रयोगः नप्ता इति शब्दस्य यः अर्थः तस्य एकदेशभूतः अर्थः अस्ति मूलपुरुषः चैत्रः अस्ति तर्हि यथा वसिष्ठस्य नप्ता व्यासः तत्र मूलपुरुषः वसिष्ठः एवञ्च वसिष्ठस्य नप्ता व्यासः इति कथं प्रयोगः एवं प्रयोगः अस्ति लोके नित्यसापेक्षत्वात् तत्र अन्वयः भवति एवञ्च अन्वयः स्वीक्रियते यदि नप्ता इति वृत्तेः समुदायार्थः अस्ति चेदपि समुदायार्थस्य एकदेशे चैत्रः अन्वेति चैत्रपदार्थः अन्वेति एवं वसिष्ठस्य नप्ता व्यास इत्यत्र नप्तुपदार्थस्य एकदेशभूते अर्थे वसिष्ठः अपि अन्वेति नित्यसापेक्षेषु एकदेशेऽपि अन्वयः स्वीक्रियते एवं भोक्तुं पाकः भुक्त्वा पाकः इत्यत्रापि द्रष्टव्यम् भोक्तुं पाकः पाकः इत्यत्र पचुधातोः अर्थः व्यापारः भोक्तुमिति तुमुन्नन्तस्य अर्थः तत्र पाकक्रियायाम् अन्वेति तत्र घञ्वृत्त्येन अपि भावः उच्यते तत्र
समुदाय एकदेशे भोक्तुमित्यस्य अन्वयः अस्ति। तद्वदेव भुक्त्वा पाकः इत्यत्रापि द्रष्टव्यं। कश्चन भुक्त्वा पाकं करोति, तदानीं भुक्त्वा पाकः इति प्रयोगेपि भुक्त्वा इति त्वाप्रत्ययान्तस्य गुणीभूते व्यापारे अन्वयः भवति। तादृश अन्वयः नित्यसापेक्षे स्वीक्रियते इत्याशयः। वाक्यपदीये अपि समासविषये उक्तमस्ति। सम्बन्धिशब्दः सापेक्षो नित्यं सर्वः समस्यते। वाक्यवत्सा व्यपेक्षा हि वृत्तावपि न हीयते। देवदत्तस्य गुरोः कुलमिति वाक्ये व्यपेक्षा सामर्थ्यं भवति। गुरुकुलमिति समासे कृते पुनः देवदत्तस्य इति प्रयोगे तत्रापि अन्वयः अस्ति। सम्बन्धिशब्दः इति कारणेन सापेक्षः अतः समस्यते। सम्बन्धिशब्दः सापेक्षः नित्यं सर्वः समस्यते। गुरु कुलम् इत्यनयोः सम्बन्धः अस्ति, नित्यसापेक्षः भवति इति तत्र समासः। वाक्ये यथा व्यपेक्षा अस्ति, सा व्यपेक्षा वृत्तौ अपि न हीयते, वृत्तौ अपि वर्तते एव। एवञ्च समस्तत्वेन प्रयुज्यते इति आशयः। पुनः अतिप्रसङ्गं शङ्कते पूष्णसारे। अतिप्रसङ्गम् आशङ्क्य समासत्ते कारिका कृत्वोत्साह त्वा तुमुन्वत्सुरिचेत् सन्ति हि क्वचित्। अतिप्रसङ्गो नोद्भाव्यो अभिधानस्य समाश्रयात्। कृत्वोर्थाः कृत्वोर्थप्रत्ययाः त्वा तुमुन्वत् स्युः। त्वाप्रत्ययस्य तुमुन् प्रत्ययस्य च अर्थस्य अन्वयः यथा तत्र पाकः इत्यत्र भवति, भुक्त्वा पाकः, भोक्तुं पाकः, तत्र यथा अन्वयः तथा अन्यत्रापि स्वीक्रियताम्। भोक्तुं पाकः, भुक्त्वा पाकः इत्यादौ तुमुन्नुलौ क्रियायां क्रियार्थायां समानकर्तृकयोः पूर्वकाले इति क्रियावाचकोपपदे क्रिययोः पूर्वोत्तरकाले विधीयमाना अपि तुमुन्नादयो गुणभूतां ताम् आश्रित्य गुणभूतां ताम् आदाय यथा जायन्ते तथा कृत्वोर्थाः अपि स्युः। वस्तुतः समानकर्तृकयोः पूर्वकाले त्वाप्रत्ययः। पुनः तुमुन्नुलौ क्रियायां क्रियार्थायां तुमुन भोक्तुं पाकः। पाचको व्रजति नुल् क्रियार्थायां क्रियायां। तत्र यथा नुल् प्रत्ययः पाचको व्रजति इत्यत्र क्रियार्था क्रिया व्यजनक्रिया
पाचकः इत्यत्र तत्र नुल् भवति। नुल् तृजौ क्रियायां क्रियार्थायां, तुमुन्नुलौ क्रियायां क्रियार्थायां। तद्वद् तत्र भोक्तुं पाकः, तद्वद् व्रजनस्य तत्र पचति, तत्र पाचकः व्रजति, सः तत्र गत्वा एव पाकं करिष्यति। अतः व्रजनार्था क्रिया, व्रजनं किमर्थमस्ति? पाकार्थमस्ति। एवञ्च पाचकः व्रजति इत्यत्र तत्र नुल् भवति यथा, तथा भोक्तुं पाकः इत्यत्र यथा तुमुल् भवति यथा, तथा अत्र तिङन्तक्रिया नास्ति, परन्तु तत्र गुणभूता क्रिया अस्ति भोक्तुं पाकः इति। भोक्तुं पचति इत्यत्र वस्तुतः तुमुल् भवति, तुमुल्नुलो क्रियायां क्रियार्थायां। समानकर्तृकयोः पूर्वकाले इति क्त्वाप्रत्ययः भवति भुक्त्वा पाकः, परन्तु भोक्तुं पाकः इत्यत्र पाक इत्यत्र गुणभूता क्रिया अस्ति, तत्र भोक्तुमित्यस्य अन्वयः। तद्वदेव पाकः इत्यत्रापि यदि एवं साधुत्वं वक्तुं शक्यते तर्हि कृत्वर्थप्रत्ययानामपि एवं साधुत्वं वक्तुं शक्यते। एवञ्च गुणभूतां तामादाय यथा तुमुल् नुल् आदयः प्रत्ययाः जायन्ते तथा कृत्वोर्थाः अपि स्युः। एकः पाकः इत्यत्र एकस्य सकृच्च कृत्वोर्थशब्दः एकवारमित्यर्थे सकृत्। द्वौ पाकौ त्रयः पाकाः चत्वारः इत्यत्र द्वित्रिचतुर्भ्यः सुच्। द्विः पाकः, त्रिः पाकः, चतुः पाकः, सुच् प्रत्ययान्ताः शब्दाः। पञ्चकृत्वः, पञ्चेत्यत्र कृत्वसुच् प्रत्ययः, तथा च सकृत्पाकः, द्विस्त्रिश्चतुः पाकाः इत्याद्यपि इति चेत्, एवं प्रयोगाः भविष्यन्ति इति चेत् इष्टावत्तिः, इष्टमेव तत्र तादृशप्रयोगाः इष्टाः। पञ्चकृत्वः पाकाः इत्यपि चतुः पाकाः इत्यपि प्रयोगाणां साधुत्वम् एवञ्च इष्टमेव तादृश इष्टा एव तादृशप्रयोगाः। किं कारणं? दुर्वचनमिति, दुर्वचनमिति प्रयोगः अस्ति। सूत्रकारस्यापि प्रयोगः दुर्वचनेचि दुर्वचनमित्यादि, दुर्वचनमित्यादि दर्शनात्। एवं तर्हि यत्र कुत्रापि असाधुत्वम् अस्ति तर्हि किं वक्तव्यं? तत्र अतिप्रसङ्गः कथं वारयितुं शक्यते? तर्हि अनभिधानात्, अनभिधानम्, अभिधानम् अनभिधानम् इत्यस्ति। यत्र अभिधानमस्ति शिष्टैः प्रयुक्तत्वम् अभिधानं, शिष्टैः प्रयुक्तत्वम् अस्ति इति कारणेन एतादृशप्रयोगाः साधवः। शिष्टैः अप्रयुक्ताः शब्दाः शास्त्रेण अनुमताः अपि न प्रयोज्याः। यथा अतिप्रसङ्गस्तु अनभिधानात् न
यत्र अतिप्रसङ्गः स्यादिति सन्देहः तत्र अनभिधानात् सः प्रयोगः नास्ति इति वक्तव्यम्। तत्र दृष्टान्तमाह न हि वचिरन्तिपरः प्रयुज्यते इत्याद्यभियुक्तोक्तरीत्या समासेयम्। वचधातोः प्रथमपुरुष लटि प्रथमपुरुष बहुवचनं नास्ति, प्रयोगे नास्ति। शास्त्रेण तत्र रूपं निष्पादयितुं शक्यते। वक्ती वक्तः तदनन्तरं प्रथमपुरुष बहुवचनं किं वचधातोः लटि प्रयोगः नास्ति। शिष्टैः तत्र अन्तिपरः वचधातुः न प्रयुज्यते। एवञ्च तत्र अभियुक्तानां कथनमिदं न हि वचिरन्तिपरः प्रयुज्यते। तद्वत् यत्रापि प्रयोगः कृत्वसुजादीनां कृत्वर्थानां प्रयोगः न इष्यते तर्हि शिष्टैः न प्रयुज्यते इति कृत्वा शासनीयम्। केचित्तु संख्यायाः क्रियाभ्यावर्तिगणने कृत्वसु इत्यत्र क्रियाग्रहणं व्यर्थं तस्या एव अभ्यावृत्तिसम्भवेन सामर्थ्यात् तल्लाभात् तथा च साध्यमात्र स्वभावक्रियालाभाय तदिति वाच्यम्। केचित्तु एवं वदन्ति संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसु च इत्यत्र क्रियाग्रहणस्य आवश्यकता नास्ति। अभ्यावृत्तिः क्रियायाः एव सम्भवति। अन्यस्य द्रव्यस्य वा गुणस्य वा अभ्यावृत्तिः न सम्भवति, क्रियायाः एव सम्भवति। एवञ्च तत्र क्रियाशब्दः व्यर्थः। एवं किमर्थं तत्र क्रियाशब्दः दत्तः? एवञ्च साध्यमात्र स्वभावक्रियालाभाय तत्र क्रियाभ्यावृत्तिः नाम साध्यक्रियायाः अभ्यावृत्तिः तद्गणने एव कृत्वसुच् तथा कृत्वसुदर्थे प्रत्यान्तशब्दाः साकृत द्विः त्रिः इत्यादयः। एवम् एतत् सत्यं वा? न च पाक इत्यादौ तादृशीति नातिप्रसङ्गः। पाकः इत्यत्र साध्यक्रिया नास्ति। अतः द्विः पाकः त्रिः पाकः इति न भवति। द्विः पचति त्रिः पचति सकृत् पचति पञ्चकृत्वः पचति इत्यादि प्रयोगाः भविष्यन्ति। इति चेत् किं दुर्वचनमिति च द्विप्रयोगो दुर्वचनमिति व्युत्पत्त्या दुर्वचने चेति ज्ञापकं वा आश्रित्य उपपादनीयमिति आहुः। ते वदन्ति यदि तत्र द्विः पाकः त्रिः पाकः इत्यादि प्रयोगाः असाधवः तर्हि दुर्वचनमिति कथम्? दुर्वचनमिति तत्र सूत्रे दुर्वचने चेति सूत्रे अस्ति। अतः ज्ञापकमाश्रित्य साधनीयम्। एवञ्च तत्र प्रायेण साध्यक्रियायामेव कृत्वसुजातीनाम् अन्वयः।
परन्तु अन्यत्र कथं यदि दिहि पाकः इति प्रयोगः अस्ति तर्हि कथं तद् निर्वचनम् इत्यस्य ज्ञापकत्वं स्वीकृत्य उपपादनीयं साधनीयमिति अपि वदन्ति।